अभिवादये अहमस्मि नारायण दत्तमिश्रः अत्र भवतां स्वागतम् एतस्मिन् डीडी न्यूज़ वार्ता प्रसारणे आदौ प्रमुखाः वार्ताः। पश्चिमेशिया संकटानुगुणं प्रधानमन्त्रिणः नरेन्द्रमोदिनः अध्यक्षतायां सुरक्षा सम्बद्ध केन्द्रीय समितेः जातं समुपवेशनम् ऊर्जा खाद्य सुरक्षा सम्बद्धानां विषयाणाम् अभवत् समीक्षा। एतस्मिन् समुपवेशने प्रधानमन्त्रिणा तावत् आवश्यकवस्तूनाम् उपलब्धिं सुनिश्चेतुं प्रदत्ताः अत्र विनिर्देशाः। संयुक्तराज्य अमेरिकीय राष्ट्रपतेः डोनाल्ड ट्रम्प इत्येतस्य ईरान संघर्षमालक्ष्य वक्तव्यविशेषः। ईरान देशात् अचिरात् बहिः निस्सरेत् संयुक्तराज्य अमेरिकादेशः। एतन्मध्ये परम् ईरान देशेन बहरीन देशे अमेज़ॉन केन्द्रम् आक्रान्तम्। पश्चिमबङ्गालराज्ये एप्रिल मासस्य 29 दिनाङ्के जायमानस्य द्वितीयचरणस्य निर्वाचनाय नामाङ्कनमद्य भवानीपुरे ममतां विरुध्य सुवेन्दु अधिकारी इत्यसौ कुर्यात् नामाङ्कनम्। असमराज्ये राहुल गान्धी अमित शाहः च कुर्याताम् अद्य प्रचाराभियानम्। संसदः अर्थसङ्कल्पसत्रस्य अन्तिमदिने अद्य अभ्युपगतं भवेत् विशिष्टं विधेयकद्वयम्। राज्यसभायामपि अमरावतीम् आन्ध्रप्रदेशस्य राजधानीं विधातुं विधेयकं प्रस्तुतं स्यात्। लोकसभायां CAPF इत्येतस्य विधेयकस्य अभ्युपगमनाय स्यात् चर्चा। नासा इत्येतस्य आर्टेमिस् 2 मिशन् इत्याख्यस्य विशेषाभियानस्य भवेत् प्रवर्तनमद्य। 270-19-शततमाब्दात् पश्चात् प्रथमवारं चन्द्रः स्यात् मानवपदचापसाक्षी। 10 दिवसेषु चन्द्रपरिक्रमणं विधाय प्रत्यावर्तिताः स्युः अन्तरिक्षयात्रिणः। साम्प्रतं वार्ताः विस्तृतीकृताः। पश्चिमेशिया संकटानुगुणं ह्यः प्रधानमन्त्रिणः नरेन्द्रमोदिनः अध्यक्षतायां सुरक्षा सम्बद्ध केन्द्रीय समितेः समुपवेशनम् अनुष्ठितम् अभवत्। तत्र ऊर्जा खाद्य सुरक्षा सम्बद्धानां विषयाणां विशिष्य समीक्षा जाता। प्रधानमन्त्रिणा तावत् आवश्यकवस्तूनाम् उपलब्धिं सुनिश्चेतुम् अत्र भृशं विनिर्देशाः अपि प्रदत्ताः। ह्यः तावत् असमराज्यस्य धेमाजी जनपदस्य गोगामुखस्थले भाजपा इत्येतस्मै दलाय प्रत्याशिपरं समर्थनम् अभिलक्ष्य प्रधानमन्त्री नरेन्द्रमोदी विशाल जनसभां सम्बोधितवान्। एतस्यां जनसभायां स्थानीयजनानां भाजपा इत्येतस्य दलस्य कार्यकर्तॄणां च बहवी संख्या दृष्टिं गता। केन्द्रप्रशासनस्य विविधाः कल्याणकारिणीः योजनाः समेत्य असमराज्ये सम्पन्नानि विकासकार्याणि च अत्र प्रधानमन्त्रिणा विस्तरेण निरूपितानि। तेन उक्तं यत् यन्त्रद्वयोपमितं केन्द्रराज्यगतं सर्वतः सहकारी यमलप्रशासनं गत 10 वर्षेषु असमराज्यस्य सविशेषं विकासं विहितवत् इति। प्रधानमन्त्रिणा सहैव अत्र सम्बोधनक्रमे स्वकीयः दृढविश्वासः अपि अभिव्यक्तः यदैषमः विधानसभानिर्वाचने कांग्रेसदलस्य पुनरपि पराजयः निश्चितप्रायः इति। इस बार बीजेपी एनडीए सरकार की हैट्रिक लगनी तय है। आप मुझे बताइए, हैट्रिक होगी कि नहीं होगी? और जोर से बताइए, हैट्रिक होगी कि नहीं होगी? और कांग्रेस के पराजय की भी हैट्रिक होने वाली है। असम लगातार तीसरी बार बीजेपी एनडीए सरकार बना रहा है और कांग्रेस के जो सो कॉल्ड राजकुमार है ना, उनकी तो पराजय की सेंचुरी आने वाली है। प्रधानमन्त्री तावत् तत्र कांग्रेसदलं प्रति तदीयं राजनीतिकं वैफल्यम् आधृत्य अपि सबलं वाक्सन्धानं विहितवान्। तेन कांग्रेसदलीय प्रशासनावधौ आनीतस्य साम्प्रदायिकहिंसापरस्य विधेयकस्य अपि भृशं भर्त्सना कृता। असौ तत्र अवदत् यत् विधेयकं तत् सर्वथा साम्प्रदायिकमनोवृत्तिमयमासीत्। अत एव तदा भाजपा इत्येतेन दलेन विधेयकस्य
तस्य विधिरूपप्रवर्तनम् अवरुद्धमासीत्। प्रधानमन्त्री एतदेव तथ्यं संस्मरन् उक्तवान् यत् कांग्रेसदलम् अधुना पुनरपि असमराज्ये तादृशमेव विधिस्वरूपमानेतुं प्रयासरतमस्ति इति ध्यात्वा जनैः विशिष्य जागरूकैः भाव्यम् इति। ह्यः एव प्रधानमन्त्री मोदी असमराज्यस्य विश्वनाथ जनपदान्तर्वर्तिनि बेहाली स्थले अपि भाजपा इत्येतद्दलीय प्रत्याशी समर्थनं लक्ष्यीकृत्य विशाल जनसभां सम्बोधितवान्। तत्रापि महान् जनसम्मर्दः दृष्टिं गतः। प्रधानमन्त्रिणा असमराज्यस्य जनाः स्मारिताः यत् कांग्रेसदलेन असमपर्यटनक्षेत्रस्य ध्वंसनाय वस्तुतः पूर्वम् आयासितमासीत्। प्रधानमन्त्रिणा आक्षिप्तं यत् कांग्रेसदलम् अवैधाधिकारप्रवृत्त्या सह स्थानादीनां ग्रहणस्य समर्थनं करोति, परं तावद् असमराज्यस्य सम्पूर्णसुरक्षा तु अत्रत्यानां नागरिकाणां सुविचारितमतदानप्रयोगाधीना एव इति। कांग्रेसदलीया वरिष्ठनेत्री प्रियंका गान्धी इत्यसौ अपि असमराज्यस्य प्रवासे अस्ति, यत्र असौ आगामिनिर्वाचनमालक्ष्य विशेषप्रचाराभियाने संलग्ना दरीदृश्यते। असमप्रवासावधौ असौ अनेकजनसभासु सहभागं विधातुं स्वदलपक्षे तत्र वातावरणस्य निर्माणार्थं च सिद्धा। एतस्मिन्नेव क्रमे असौ नाजिरास्थले जनसभां सम्बोधितवती, यत्र असौ जनतां कांग्रेसदलम् उद्दिश्य समर्थयितुम् अध्यर्थितवती। पेट्रोलियम एंड नेचुरल गैस इत्येतस्य मन्त्रालयस्य संयुक्तसचिवपदासीनया सुजाता शर्मा इत्येतया उक्तं यत् भारतप्रशासनेन आगामिमासद्वयाय अपरिष्कृततैलस्य आपूर्तिः सुरक्षिता अस्ति। असौ उक्तवती यत् देशे पर्याप्तम् अपरिष्कृततैलस्य भाण्डागारमस्ति। परिष्करणशालाः च अधिकतमक्षमतया कार्यं कुर्वन्ति। तया सूचितं यत् वैश्विकतैलमूल्यानाम् अस्थैर्यात् गार्हिकोपभोक्तॄणां रक्षणाय भारतप्रशासनेन उत्पादशुल्के न्यूनीकरणं विहितमस्ति, येन उपभोक्तारः वैश्विकमूल्यवृद्ध्या पीडिताः न भवेयुः। लगभग 2 महीने पहले जो ब्रेंट $70 पर बैरल की रेंज में चल रहा था, वो आज $100 के ऊपर पहुंच चुका है। इसके बावजूद घरेलू उपभोक्ताओं के लिए पेट्रोल डीजल की दरों में कोई वृद्धि नहीं की गई है। घरेलू उपभोक्ताओं को इंटरनेशनल जो वॉलेटिलिटी है प्राइसेस में, उससे बचाने के लिए आप जानते हैं भारत सरकार ने एक्साइज ड्यूटी को कम किया ताकि घरेलू उपभोक्ताओं को बचाया जा सके और प्राइस में कोई भी वृद्धि न हो। मैं सभी देशवासियों से विनम्र निवेदन करना चाहूंगी कि इसके चलते कृपया पैनिक बाइंग से बचें। कल हमने लगभग 60 लाख सिलेंडर डिलीवर किए हैं। पश्चिमेशिया क्षेत्रीय घटनाक्रमानुगुणम् अन्तर्मन्त्रालयीय पत्रकारवार्ता सम्मेलनं ह्यः आयोजितम् अभवत्, यत्र कृषि कृषक कल्याण मन्त्रालये अतिरिक्त सचिवपदासीना मनिन्दर कौर द्विवेदी इत्यसौ आगामि वर्षाकालिकसस्येभ्यः मन्त्रालयस्य सज्जतायाः विषये सूचितवती। असौ अवदत् यत् वैश्विकस्थितिं निरीक्षमाणेन मन्त्रालयेन व्यापकस्तरे समीक्षा विहिता अस्ति, अथ समस्तस्य आवश्यकभूतस्य निवेश्य साकल्यस्य सज्जतायाः पूर्णता अपि आसादिता अस्ति। राज्यैः सह समन्वयेन साधितेन आकलनेन तावत् पुष्टिः अभवत् यत् ऐषमः वर्षर्तुकालिकसत्राय पर्याप्तमात्रायां बीजानाम् उपलब्धिः अस्ति इति। On 30th, the Secretaries of Fertilizer as well as Agriculture jointly took a VC with all the state agriculture secretaries, in which it was emphasized that the macro availability should translate into an equitable and a timely distribution in the last mile. States have also been requested to take up special drives so that there is no hoarding or black marketing or cross-border smuggling or diversion of fertilizer to non-agricultural uses. The states have also been asked to encourage biopesticides and other sustainable methods, so we are in a comfortable position with agrochemicals as of today. The price situation is also being monitored for the wholesale prices of all agro-commodities. By and large, they are within the normal range as they have been in the past few years. डोनाल्ड ट्रम्प इत्येतस्य ईरान संघर्षमालक्ष्य वक्तव्यमागतम् अस्ति। ईरानदेशात् अचिरेण बहिः निस्सरेत् संयुक्तराज्यामेरिकादेशः इति तावत् तस्य वक्तव्यस्य सारः। परम् एतन्मध्ये ईरानदेशेन बहरीनदेशे अमेज़ान् केन्द्रमाक्रान्तम् इत्यपि विशिष्टं तथ्यम्।
पश्चिमबङ्गालराज्ये एप्रिल् मासस्य 29 दिनाङ्के भाव्यस्य द्वितीयचरणस्य निर्वाचनाय नामाङ्कनम् अद्य। भवानीपुरे ममता बनर्जी इत्येतां विरुध्य सुवेन्दु अधिकारी इत्यसौ नामाङ्कनं कुर्यात्। तावत् तत्र असमराज्ये राहुल गान्धी अमित शाहः च प्रचाराभियाने संलग्नौ दृश्यते। संसदः अर्थसङ्कल्पसत्रस्य अन्तिमदिने अद्य अभ्युपगतं भवेत् विशिष्टं विधेयकद्वयम् इति सबलम् आकल्यमानम्। राज्यसभायामपि अमरावतीम् आन्ध्रप्रदेशस्य राजधानीं विधातुं विधेयकं प्रस्तुतं भवेत्। लोकसभायां तावत् CAPF इति विधेयकस्य अभ्युपगमनाय चर्चा जायेत। नौसैन्यबलेन गाइडेड मिसाइल फ्रिगेट धूनागिरी इत्याख्यः उन्नतः स्वदेशी जलपोतः स्वसमूहे सद्यः एव सम्मिलितः अस्ति। एष जलपोतः प्रोजेक्ट 17A इत्येतस्य अन्तर्गतं नीलगिरिश्रेण्याः पञ्चमः जलपोतः अस्ति, यः कोलकातानगरस्थिते GRSC इत्यत्र भारतीयनौसेनार्थं समर्पितः जातः। P-17A इत्येतेषु योद्धृपोतेषु P-17 इत्येतेषाम् अर्थात् शिवालिकश्रेणीगतानां योद्धृपोतानां तुलनायाम् एष धूनागिरी इत्याख्यः जलपोतः उन्नतायुधैः संयुक्तः अस्ति। लोकसभायाम् ऐषमः आन्ध्रप्रदेश पुनर्घटन विधेयकस्य अभ्युपगमनं जातम्। विधेयकम् एतत् 14-2000 अब्दे आनीतम् अधिनियमं संशोधयति, अथ च अमरावती मात्रमेव आन्ध्रप्रदेशस्य राजधानीत्वेन वैधानिकस्वरूपं प्रदातुं सर्वतः अङ्गीकरोति। तावत् लोकसभायां सम्बद्धे चर्चाक्रमे कांग्रेस, भाजपा, TDP इत्येतानि दलानि विधेयकमेतत् सर्वतः समर्थनं प्रायच्छन्। एवं भविष्ये अमरावतीम् अतिरिच्य काचिदन्या अपि नगरी राजधानी स्यात् इत्येतत् निर्णयपरिवर्तनपरं भावि किमपि प्रयत्नजातं सर्वतः निष्फलं भवेत्। YSR कांग्रेस इत्येतस्य दलस्य सदस्याः परम् एतद्विरोधे सदनात् बहिर्गमनं विहितवन्तः। तावत् गृहराज्यमन्त्री नित्यानन्द राय इत्यसौ चर्चाक्रमिके उत्तरप्रदानावसरे उक्तवान् यत् एतस्मिन् विषये आन्ध्रप्रदेश विधानसभातः प्राप्ते संकल्पे लोकसभायां सर्वेषामेव सहमतिः जाता इति। नासा इत्येतस्य आर्टेमिस् 2 मिशन् इत्याख्यस्य विशेषाभियानस्य प्रवर्तनम् अद्य जायेत। 270-19-तमाब्दात् पश्चात् प्रथमवारं मानवपदचापसाक्षी स्यात् चन्द्रः। 10 दिवसेषु एव तावत् चन्द्रपरिक्रमणं विधाय अन्तरिक्षयात्रिणः सम्बद्धाः प्रत्यावर्तिताः भवेयुः। एतस्मिन्नेव क्रमे डोनाल्ड ट्रम्प इत्यसौ अपि चन्द्रयानाभियानस्य एतस्य विषये तत्र वर्धापनमपि प्रदत्तवान्। हाङ्काङ्ग् इत्यत्र संस्कृतसम्भाषणोद्देश्य सहकृतस्य प्रथमस्य वसन्तशिबिरस्य आयोजनम् अनतिचिरमेव सफलतया सम्पन्नम्। योगगोम नाम्न्या संस्थया संस्कृतसम्भाषणोद्देश्य सहकृतः प्रथमः वसन्तशिबिराख्यः कार्यक्रमः वस्तुतः अनतिचिरमेव आयोजितः आसीत्। एतस्मिन् शिबिरे हाङ्काङ्ग् इत्यतः अथ चीनदेशस्य बीजिङ्ग् विश्वविद्यालयतः च आगताः विशिष्टाः 10 शिक्षार्थिनः सहभागितां कृतवन्तः। ते संस्कृतेन सरलवार्तालापपुरस्सरं सुभाषितानां स्तोत्राणां च अभ्यासं विहितवन्तः। एतस्य शिबिरसमायोजनस्य उद्देश्यं तु भारताध्ययनं, बौद्धाध्ययनं, योगाभ्यासादिकं च प्रति रुचिवर्धनमात्रमासीत्। समग्रतः एष प्रयासः शिक्षार्थिषु संस्कृतभाषां प्रति विशेषम् उत्साहं जनितवान्। उपक्रमः एषः हाङ्काङ्ग् इत्यत्र संस्कृतसम्भाषणप्रसारदिशि महत्त्वपूर्णपदक्षेपत्वेन स्वीक्रियमाणः। एतद्धि वार्ता संस्करणम् अधुना सम्पद्यते। अभिनववार्ताभिः सह पुनः उपस्थास्यामः। तावत् मङ्गलं भूयात्।